गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोदिभिः प्रणो देवी सरस्वती वाचेभिर्वाजनीवती दीनामवित्रयवतु। गणेशाय नमः, सरस्वत्यै नमः, श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। नमस्ते रुद्रमन्यव उदोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या त इषु शिवतमा शिवं बभूव ते धनुः शिवा शरव्याया तव तया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशं ताभिचाकशीः। यामिषुं गिरिशं तहस्ते बिभर्ष्यस्तवे शिवां गिरित्रतां कुरु माहि गुंसि पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत्। अद्य वो जगदि वक्ता प्रथमो दैव्योऽभिषक् अहिगुंस्य सर्वान् जम्बयन् सर्वा शयातु धान्यः। असव्यस्ताम्रो अरुण उत भभ्रुः सुमङ्गलः। ये क्षेमाकुं रुद्रा अभितो दिक्षश्रुता सहस्रशो वै शागुं हेडैमहे। असव्यो विसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः। उदैनं विश्वा भूतानि सदृष्टो मृडयाति नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्त्वानोऽहं तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुपयोरात्नियोर्ज्यां याश्च ते हस्त इषवः पराता भगवो वप। अवतत्य धनुस्त्वगुं सहस्राक्षशतेषु धे निशीरशल्यानां मुखा शिवो नः सुमना भव। विज्यं धनुः कपर्दिनो विशल्यो बाणवागुम् उता अनेशन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परीते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुदिस्तवारे अस्मन्निदेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ शान्ति।